ईपीजी पाठशालायां भवतां सर्वेषामपि स्वागतं व्याहरामः। अहं ज्ञानेन्द्र सापकोटा, श्री बाबडेश्वर संस्कृत महाविद्यालय, श्री सांदीपनी विद्यानिकेतनं, पोरबन्दरं, गुजरातं व्याकरणविभागे तत्र अध्यापनरतोऽस्मि। इदानीं पञ्चसन्धिप्रकरणे सिद्धान्तकौमुद्याः विसर्गसन्धौ स्वादिसन्धौ च अद्य अस्माभिः केचन विचाराः प्रस्तूयन्ते। तत्र विसर्गसन्धौ विसर्गमात्रोद्देश्यकत्वेन अस्य विसर्गसन्धित्वं, स्वादिसन्धौ स्वादयः केचन आदिपदग्राह्याः रेफादयः ते सर्वे उद्देश्यत्वेन वर्तन्ते, अतएव स्वादिसन्धिः इति तस्य नाम सिद्धान्तकौमुद्यां दत्तम्। अत्र तावत् विसर्गसन्धौ विधेयानुसारम् अस्माभिः केचन विभागाः कृताः सन्ति। उद्देश्यः विसर्ग एव वर्तते, परन्तु विधेयाः विभिन्नाः वर्तन्ते। तत्र तावत् विसर्गसन्धेः विभागाः, यत्र विसर्गमुद्दिश्य विसर्ग एव विधीयते स विसर्गविधिः, यत्र विसर्गमुद्दिश्य लोपो विधीयते स लोपविधिः, एवं सत्त्वविधिः, षत्वविधिः, जिह्वामूलीयोपद्मानीयविधिश्च सर्वेपि विधयः अत्र तावत् प्रस्तूयन्ते। सर्वप्रथमं विसर्गविधिः। शर्परे विसर्जनीय इति सूत्रं। शर् परो यस्मात् इति बहुव्रीहि वर्तते। सूत्रस्य वृत्तिः अस्ति शर्परे खरि विसर्जनीयस्य विसर्जनीयस्यादिति। विसर्जनीयस्य विसर्जनीयविधानं किमर्थम् इति विचारणीयम्। उदाहरणे तावत् कः सरु इत्यत्र विसर्जनीयस्य स इति सूत्रेण तकारे खरि परतः सत्वं प्राप्नोति, तं प्रबाध्य शर्परे विसर्जनीय इत्यनेन सकारे शरि परतः यतः खर् तकारः तस्मिन् परतो विसर्जनीयस्य विसर्ग विधीयते, विसर्गविधानसामर्थ्यात् सत्वं न भवति। एतावता विसर्गस्य स्थाने विसर्जनीय एव यः विहितः सः विसर्गः सत्वं निवारयति इत्यागतम्। द्वितीयं सूत्रं विसर्गस्य स्थाने विसर्गविधायकं वा शरि इति वर्तते। शरि परे विसर्जनीयस्य विसर्जनीय एव वा स्यात्। इदं सूत्रं विकल्पेन विसर्जनीयस्य स्थाने विसर्जनीयमेव विदधाति। उदाहरणे हरिः शेते इत्यत्र विसर्जनीयस्य स इति सूत्रेण खरि शेते घटकसकारे परतः यत् सत्वं प्राप्तं तद् प्रतिषिध्य सूत्रेणानेन विसर्जनीयः विधीयते। एवं च विसर्जनीयविधानसामर्थ्यात् सत्वं न भवति। तथा च हरिः शेते इति विसर्गघटितम् एकं रूपं भवति। वाशरि इति सूत्रस्य वैकल्पिकत्वात् हरिष्येते इति विसर्जनीयस्य सः इति सूत्रेण सत्वे कृते तस्य श्चुत्वेन शकारे जाते हरिष्यते इति शकारद्वयघटितमपि रूपं सिद्धं भवति। अग्रिमो विधिः वर्तते लोपविधिः। तत्र विधायकम् एकं वार्तिकं वर्तते खर्परे शरि वा विसर्गलोपो वक्तव्य इति। खर्परः यस्मात् तादृशे शरि परतः विकल्पेन विसर्गस्य लोपो वक्तव्यः। उदाहरणं वर्तते रामः स्थाता इति। तत्र खर् वर्तते थकारः, तस्मिन् परतः शर् वर्तते स्थाता घटकः सकारः, तस्मिन् सकारे परतः रामः इति यः विसर्ग अस्ति तस्य लोपः विकल्पेन भवति। एवं च राम स्थाता इति विसर्गरहितमपि रूपं सिद्धं भवति। वार्तिकमिदं विकल्पेन प्रवर्तते, अतएव रामः स्थाता इत्यत्र विसर्जनीयस्य सत्वे कृते रामस्थाता इति सकारद्वयघटितमपि रूपं साधु भवति इति ज्ञातव्यम्। एवं लोपविधिः समाप्तः। इदानीं विसर्गमुद्दिश्य सत्वमपि कानिचन सूत्राणि विदधति। तत्र तावत् सोपदादौ इति मुख्यं सूत्रं। विसर्जनीयस्य सः स्याद् अपदाद्योः कुप्पोः परयोः इति सूत्रस्य वृत्तिः वर्तते, परन्तु अस्य सूत्रस्य पाशकल्पककाम्यस्विति वाच्यमिति वार्तिकेन नियमनं क्रियते। एवं च पाशादिशब्दघटकयोः कुप्पोः परयोरेव सूत्रमिदं प्रवर्तते। एवं च उदाहरणानि अपि सोपदादौ इति सूत्रस्य पाशकल्पादि शब्दघटकान्येव वक्तव्यानि।
तत्र प्रथमं तावदुदाहरणं पयः पाशमिति। तत्र पयः इति यः विसर्गः तस्य पाशम् इति पाशशब्दघटके पकारे परतः सकारः जातः, एवं च पयस्पाशमिति सकारघटितं रूपं सिद्धं भवति। एवं कल्पप् शब्दे परतः यशस्कल्पम् इति रूपं, यशः कल्पम् इति विग्रहो वर्तते। यशः काम्यति इत्यत्र यशस्काम्यति इति सकारघटितं रूपं सिद्धं भवति। वार्तिकं वर्तते अनव्ययस्य इति वाच्यम्। अव्ययघटकः यदि विसर्गः भवति चेत् तस्य विसर्गस्य सत्वं न भवति। प्रातर् इति शब्दः अव्ययं वर्तते, तस्य प्रातर्शब्दस्य यः रेफः तस्य विसर्गः जातः, तस्य विसर्गस्य कल्पम् इति शब्दे परतः सोपदादौ इति सूत्रेण विसर्गस्य स्थाने सत्वं प्राप्तं। तच्च सत्वं वार्तिकेनानेन निषिध्यते, एवं च प्रातः कल्पमिति विसर्गघटितमेव रूपं साधु भवति। पाशकल्पककाम्येषु इति वाच्यम् इति वार्तिकेन काम्ये परतः यः विसर्गस्य सकारः भवति इत्युक्तं, तत्र काम्ये रोरेवेति वाच्यमिति वार्तिकेन काम्ये परतः रोरेव विसर्गः, रोरेव विसर्गस्य स्थाने सत्वं भवति। अन्यस्य रेफादिकस्य विसर्गस्य स्थाने सत्वं न भवति इत्युच्यते। एवं च गीः काम्यति इत्यत्र यः गीर् शब्दः वर्तते, तत्र गीर् इति रेफस्यैव विसर्गः जातः अस्ति, न तु रुशब्दस्य विसर्गः। अत एव काम्यशब्दः परतस्तु वर्तते, परन्तु रोः विसर्गः नास्ति। अत एव गीः काम्यति इति विसर्गघटितमेव रूपं साधु भवति। तत्र सोपदादौ इति सूत्रेण सत्वं न भवति इति बोद्धव्यम्। अग्रिमं सूत्रं सत्वविधायकं नमस्पुरसोर्गत्योः इति वर्तते। गतिसंज्ञयोः नमस्पुरशब्दयोः विसर्गस्य सः स्यात् कुप्पोः परयोः। नमस्पुरसोर्गत्योः इति सूत्रे नमः करोति इति उदाहरणं। तत्र नमः इति गतिसंज्ञकः, तस्य गतिसंज्ञकस्य करोति इति कवर्गे परतः नमस् शब्दस्य यः विसर्गः तस्य विसर्गस्य सकारः भवति, एवं च नमस्करोति इति रूपं सिद्धं भवति। नमस् शब्दस्य गतिसंज्ञकत्वं साक्षात् प्रवृत्तिनि च इति सूत्रेण क्रियते। पुरःशब्दस्य गतिसंज्ञकत्वं पूर्वव्ययमिति सूत्रेण क्रियते। एवं च नमस्करोति इति रूपं सिद्धं। पुरः करोति इत्यत्र पुरस्करोति इत्यपि रूपं सिद्धं भवति। अग्रिमं सूत्रं सत्वविधायकं तिरशोऽन्यतरस्यां तिरसः विसर्गस्य सः स्यात् कुप्पोः इति वृत्तिः। तिरः कर्ता इत्यत्र तिरशब्दस्य विसर्गः जातः, तस्य कवर्गे ककारे परतः सकारः जातः, स च सकारः विकल्पेन। एवं च तिरस्कर्ता इति सकारघटितं रूपं, पुनः तिरसोऽन्यतरस्याम् इति सूत्रस्य अप्रवृत्तौ तिरः कर्ता इति विसर्गघटितमपि रूपं भवति। अग्रिमं सूत्रं वर्तते यत् सूत्रं सत्वं विदधाति अतः क्रिकमिकंस कुम्भपात्रकुशाकर्णी श्वनव्ययस्य। अतः इति पञ्चम्यन्तं वर्तते, अत एव अकारादिति आयाति। अकारादुत्तरस्य अनव्ययस्य विसर्गस्य समासे नित्यं सकारादेशः स्यात् करोत्यादिषु परेषु इति सूत्रस्य वृत्तिः। अयः कारः इति उदाहरणम्। अत्र अकारः वर्तते, अयशब्दघटकः यकारोत्तरवर्ती अकारः, तस्मात् उत्तरस्य विसर्गस्य समासे नित्यं सकारादेशः भवति करोत्यादिषु परेषु। कार इति क्रिधातुः परतः वर्तते, अयः कारः इत्यत्र समासोऽपि वर्तते, अयसः कारः अयः कारः इति। अत एव समासे सति अयः कार इत्यत्र अयस्कार इति सकारघटितं रूपं भवति। अग्रिमं सूत्रं सत्वविधायकं वर्तते अधःशिरसि पदे इति। अधःशब्दः शिरःशब्दश्च अत्र सूत्रे गृहीतः, परन्तु प्रथमान्तः दृश्यते। सः प्रथमान्तः षष्ठ्यर्थे वर्तते, अत एव वृत्तिर्लिखिता एतयोर्विसर्गस्य सादेशः स्यादिति पदशब्दे परतः। उदाहरणं पश्यामः। अधः इति विसर्गः अधःशब्दस्य, तस्मात् पदशब्दः परतः वर्तते। अधः पदम् इत्यत्र सूत्रेणानेन
विसर्गस्य सत्त्वे कृते अधस्पदमिति रूपं सिद्धं भवति। एवं शिरः पदमित्यत्र शिरस्पदम् इति रूपं सिद्धं भवति। एवं विसर्गस्य स्थाने सकारः यः विधीयते सः सर्वोऽपि अत्र निरूपितः। इदानीं मूर्धन्योष्मविधायकानि सूत्राणि प्रतिपाद्यन्ते। तस्य नाम षत्वविधिः इति वर्तते। तत्र विसर्गस्य स्थाने षत्वम् एभिः सूत्रैः विधीयते। तत्र तावत् प्रथमतः इणः शः इति सूत्रम्। इणः परस्य विसर्गस्य षकारादेशः स्यात् पूर्वविषये इत्युक्ते कुप्पोः परयोः। इण् इति प्रत्याहारः परणकारात् गृह्यते। पाशकल्पककाम्येषु इति वाच्यमिति सोपदादौ इत्यस्मिन् सूत्रे यदुक्तमासीत् तस्मिन्नेव विषये इति तात्पर्यम्। इत्युक्ते पाशकल्पक काम्यघटक कवर्गे पवर्गे च परतः इदं सूत्रं प्रवर्तते। अत एव उदाहरणानि सर्पिः पाशम् इत्यादीनि वर्तन्ते। तत्र सर्पिः इति विसर्गस्य षत्वे कृते सर्पिष्पासम् इति रूपं सिद्धं भवति। इदुदुपदस्य चाप्रत्ययस्य इति द्वितीयं सूत्रं षत्वविधायकम्। अस्य वृत्तिः वर्तते इकारोकारोपदस्य अप्रत्ययस्य विसर्गस्य ष स्यात् कुप्पोः परयोः इति। तादृशः विसर्गः यस्य विसर्गस्य उपधायाम् इकारः वर्तते अथवा उकारो वर्तते, तादृशश्च विसर्गः यः प्रत्ययस्य वर्तते तस्य विसर्गस्य षकारो भवति कुप्पोः परयोः। निः प्रत्यूहम् इत्यत्र यः विसर्गः सः इकारो पदो वर्तते, नायं विसर्गः प्रत्ययस्य। एवं च निः इति विसर्गस्य षत्वे कृते निष्प्रत्यूहम् इति रूपं सिद्धं भवति। अत्र मुहुषः प्रतिषेधः इति वार्तिकम् इदुदुपदस्य चाप्रत्ययस्य इति सूत्रस्य प्रतिषेधार्थं वर्तते। मुहुःशब्दः यः वर्तते तस्य यः सकारः, सकारस्य स्थाने ऋत्वं, तस्य पुनः यः विसर्गः जायते सः प्रत्ययावयवः विसर्गः नास्ति। उकारोपदोऽपि वर्तते। अत एव इदुदुपदस्य चाप्रत्ययस्य इति सूत्रेण कुप्पोः परयोः मुहुःशब्दस्य विसर्गस्य षत्वं प्राप्नोति। तदेव निषेद्धुं वार्तिकमिदं प्रवर्तते मुहुषः प्रतिषेधः इति। मुहुः कामा इत्यत्र मुहुःशब्दस्य विसर्गः तत्र इदुदुपदस्य चाप्रत्ययस्य सूत्रेण षत्वे प्राप्ते वार्तिकेन निषेधे कृते विसर्गघटितं मुहुः कामा इति रूपं साधु भवति। अग्रिमं सूत्रं द्विस्त्रिश्चतुरिति कृत्वर्थे इति वर्तते। कृत्वर्थे वर्तमानानां द्विस्त्रिश्चतुरिति शब्दानां विसर्गस्य षकारो वा स्यात् कुप्पोः परयोः इति अर्थः। कृत्वसुच् प्रत्ययः वर्तते, तस्य प्रत्ययस्य यः अर्थः तस्मिन् अर्थे वर्तमानाः ये द्व्यादयः शब्दाः तेषां शब्दानां यः विसर्गः तस्य विसर्गस्य षत्वं भवति कुप्पोः परयोः। द्विः करोति इत्यत्र कवर्गः परतः मिलितः। अतः अस्य कृत्वर्थे वर्तमानस्य द्विशब्दस्य यः विसर्गः तस्य विसर्गस्य षकारे कृते दुष्करोति इति रूपं सिद्धं भवति। सूत्रमिदं विकल्पेन षत्वं विदधाति। अत एव षत्वाभावे द्विः करोति इत्यपि रूपं बोद्धव्यम्। अग्रिमं सूत्रं षत्वविधायकम् इषुषोः सामर्थ्ये इति। इस् उस् शब्दयोः विसर्गस्य शः स्यात् विकल्पेन कुप्पोः परयोः सामर्थ्ये सति। सामर्थ्यं द्वेधा भवति, व्यपेक्षारूपं सामर्थ्यम्, एकार्थी भावरूपं सामर्थ्यं च। इषुषोः सामर्थ्ये इत्यस्मिन् सूत्रे अस्माभिः व्यपेक्षारूपमेव सामर्थ्यं गृह्यते। विशिष्टा अपेक्षा व्यपेक्षा सा च वाक्ये एव भवति वैयाकरणानां मते। उदाहरणं तावत् सर्पिः करोति इत्यत्र सर्पिः इति विसर्गः, तत्र इस् इति शब्दस्य विसर्गः, तस्मात् करोति घटके कवर्गे परतः सर्पिः घटकविसर्गस्य षकारे कृते सर्पिष् करोति इति रूपं भवति। सूत्रमिदं विकल्पेन प्रवर्तते, अत एव सर्पिः करोति इत्यपि रूपं भवति। अग्रिमं षत्वविधायकं सूत्रं नित्यं समासे अनुत्तरपदस्थस्य इति वर्तते। इषुषोर्विसर्गस्य अनुत्तरपदस्थस्य समासे नित्यं शः स्यात्।
कुप्पोः परयोः इति वृत्तिः। उदाहरणं तावत् पश्यामः। सर्पिः कुण्डिका इत्यत्र सर्पिशब्दः उत्तरपदं नास्ति, कुण्डिकापदम् उत्तरपदमस्ति, तत्र विसर्गः नास्ति। यस्य विसर्गः ग्रहीतव्यः सः उत्तरपदं नास्ति, अत एव सर्पिशब्दः तद्घटकः या विसर्गः तस्य विसर्गस्य स्थाने षत्वं भवति। एवं च सर्पिः कुण्डिका इत्यत्र सर्पिष्कुण्डिका इति समासे नित्यमेव षत्वघटितं रूपं साधु भवति। एवम् अस्माभिः विसर्गमात्रोद्देशिकानि सूत्राणि तेषाम् उदाहरणानि च क्रमेण प्रस्तुतानि। इदानीं तावत् स्वादिसन्धिः प्रारभ्यते। तत्र तावत् प्रथमं रुत्वसन्धिः। रुत्वसन्धौ ससुषुरु इति एकं सूत्रं वर्तते। पदान्तस्य सस्य सदुःशब्दस्य च रुस्यादिति वृत्तिः। शिवस् अर्च्यः इत्यत्र शिवस् शब्दघटकः यः सकारः सः पदान्तसकारः। एनमेव सकारमादाय अत्र ससुषुरु इति सूत्रेण रुत्वं विधीयते। शिवस् अर्च्य इत्यत्र सकारस्य रुत्वे कृते शिवरु अर्चे इति स्थिते सूत्रमिदं प्रवर्तते अतोरोरप्लुतादप्लुते इति। अतोरोरप्लुतादप्लुते इति सूत्रेण उत्वं विधीयते प्लुतभिन्नात् ध्रस्वात् अकारात् परस्य रोः उस्यात् प्लुतभिन्ने ह्रस्वे अकारे परतः इत्यर्थः। शिवस् अर्चे इत्यत्र यः सकारस्य स्थाने रु विहितः तत्र शिवघटकाकारः प्लुतभिन्नः ह्रस्वाकारः। तस्मात् अर्चघटके प्लुतभिन्ने ह्रस्वे अकारे परतः यः रुशब्दः तस्य उकारः जातः। एवं च शिव उ अर्च्य इति स्थितिः अभूत्। अत्र आद्गुण इति सूत्रेण गुणे कृते च शिवो अर्च्य इति स्थितिः जाता। तत्र एङः पदान्तादति इति सूत्रं प्रवर्तते। अनेन सूत्रेण पूर्वरूपे कृते शिवोर्च्यः इति रूपं सिद्धं भवति। उत्तप्रसङ्गे अतोरप्लुतादप्लुते इति सूत्रात् भिन्नं सूत्रं हसि च इति सूत्रं वर्तते। अप्लुतादतः परस्य रोः स्यात् हसि इति सूत्रस्य वृत्तिः। शिवस् वन्द्यः इत्यत्र शिवस् इति सकारस्य ससुषुरु इति सूत्रेण रुत्वे कृते शिवरु वन्द्य इति स्थिते हसि च इति सूत्रं प्रवर्तते। उत्वे कृते शिव उ वन्द्य इति अस्यां स्थितौ आद्गुण इति सूत्रेण गुणे शिवो वन्द्यः इति रूपं सिद्धं भवति। एवम् उत्वमपि प्रतिपादितम्। इदानीं यत्वसन्धिः तावत् प्रतिपाद्यते। तत्र एकमेव सूत्रं भो भगो अगो अपूर्वस्य योषि भो भगोस् अघोस् इति त्रयोपि सकारान्ता निपाताः वर्तन्ते। अकारश्च अत्र निमित्तत्वेन वर्तते। एवं च एतत्पूर्वकस्य रोर्यादेशस्यादसि परे इति सूत्रस्य वृत्तिः वर्तते। अकारपूर्वकस्य रोः यकारादेशः असि परतः भोस् भगोस् अघोस् इत्यत्रापि भो भगो अघो इत्येतत्पूर्वकस्य रुशब्दस्य असि परतः यकारादेशो भवति। उदाहरणं तावत् पूर्वम् अकारपूर्वकं देवास् इह इत्यत्र अकारः वर्तते। देवा इति आकारः, ततः यः सकारः तस्य सकारस्य ऋत्वे कृते अवर्णपूर्वकः रुशब्दः मिलितः। तस्मात् इह इति अशब्दवाच्ये इकारे परतः रोः स्थाने यकारे आदेशे कृते देवाय इह इति स्थितिः जाता। अत्र लोपः साकल्यस्य इति सूत्रं प्रवर्तते। अत एव विकल्पेन यलोपे कृते देवा इह इति यकाररहितं रूपं, यलोपाभावे च देवा इह इति रूपम्। अग्रे रेफसन्धिः वर्तते। रेफसन्धिः इत्युक्ते यत्र रेफः विधीयते तत्र तावत् एकं सूत्रं रोसुपि सूत्रस्यास्य वृत्तिः अह्नो रेफादेशस्य न तु सुपि इति। अहन् अहन् इत्यत्र अहन् शब्दस्य द्वित्वे कृते अहन् शब्दात् अग्रे सुप् नास्ति, अतः तस्य अहन् शब्दस्य रेफादेशे कृते अह्नः इति सम्पूर्णस्य अहन् शब्दस्य रेफादेशः प्राप्तः। तत्रैव षष्ठीनिर्दिष्टत्वात् परन्तु अलोन्त्यस्य इति सूत्रेण अन्त्यस्य स्थाने रेफादेशः भवति। अतः अहन् इति नकारस्य स्थाने रेफादेशः कृतः। अहर् अहर् इति स्थितौ अहरहः इति रूपं सिद्धं भवति। एवं रेफविधानम् अस्माकं परिसमाप्तम्। इदानीं तावत् लोपविधानस्य विषये किञ्चिदुच्यते। सर्वप्रथमं तावत्
लोपविधाने यलोपविधानम् उच्यते। हलि सर्वेषाम् इति सूत्रेण यकारस्य लोपः विधीयते। तत्र भो भगो अगो अपूर्वस्य योषि इति सूत्रेण यकारस्य विधानम् उक्तं। स एव यः यकारः तस्य यकारस्य लघुच्चारणस्य अलघुच्चारणस्य वा यकारस्य सर्वेषां मतेन सर्वेषाम् आचार्याणां मतेन लोपः भवति हलि परतः। उदाहरणं तावत् भोस् देवा इत्यत्र भो भगो अगो अपूर्वस्य योषि इति सूत्रेण भोस् इति सकारस्य ऋत्वानन्तरं रुशब्दस्य यकारे कृते तस्य यकारस्य हलि सर्वेषाम् इति सूत्रेण लोपः भवति। एवं च भो देवा इति यकाररहितं विसर्गरहितं च रूपं साधु भवति। एवं भो लक्ष्मी इत्यत्र भो लक्ष्मी, भो विद्वद्विन्द्र इत्यत्र भो विद्वद्विन्द्र, भगो नमस्ते इत्यत्र यकारस्य लोपे भगो नमस्ते इति, अघोस् याहि इत्यत्र यकारस्य लोपे अघो याहि इति रूपं भवति। एवं अकारेपि उदाहरणानि देवास् नम्या इत्यत्र सकारस्य ऋत्वे कृते ऋशब्दस्य भो भगो इति सूत्रेण अकारपूर्वकत्वाद् यकारे कृते तस्य यकारस्य हलि सर्वेषाम् इति लोपे कृते देवा नम्या इति विसर्गरहितं यकाररहितं च रूपं भवति। एवं यलोपः परिसमाप्तः। ततः परं रेफलोपः विचार्यते। तत्र तावत् रेफलोपाय रोरि इति सूत्रं वर्तते। अत्र प्रसङ्गतः ढ्रलोपे पूर्वस्य दीर्घोण इति सूत्रमागतं। रोरि इति सूत्रं रेफस्य लोपं करोति रेफे परतः। रेफे परतः पूर्वस्य रेफस्य लोपो भवति। उदाहरणं तावत् द्रष्टव्यं। पुनर्रमते इत्यत्र पुनर्घटकाय रेफः, तस्मात् रमते घटकाय रेफः अस्ति, तत्परतः वर्तते। तस्मिन् परतः पुनर्घटकाय रेफः, तस्य रेफस्य लोपः भवति। अत्र रेफस्य लोपे कृते पुनः रमते इत्यस्यां स्थितौ सूत्रं प्रवर्तते ढ्रलोपे पूर्वस्य दीर्घोण इति। ढकार रेफ लोप निमित्तके ढकार रेफे परतः पूर्वस्य अणः दीर्घो भवति इति सूत्रार्थः। पुनर्रमते इत्यत्र अस्माभिः यः रेफस्य लोपः कृतः सः लोपः रमते घटक रेफं निमित्तीकृत्य जातः अस्ति। अतएव तादृश रेफलोपनिमित्तके रमते घटके रेफे परतः पूर्वस्य पुनः अकारस्य अणपदवाच्यस्य दीर्घे कृते पुनः रमते इति दीर्घाकारघटितं रूपं साधु भवति। एवं हरि रम्ये इत्यत्रापि रोरि इति सूत्रेण रेफस्य लोपे कृते ढ्रलोपे पूर्वस्य दीर्घोण इति सूत्रेण दीर्घेते कृते हरि रम्य इति प्रथमैकवचनेपि हरिशब्दस्य दीर्घैकारघटितं रूपं भवति। एवं च हरि दीर्घेकारघटितम् इदं रूपं साधु भवति। एतावता रेफलोपविधिः समाप्तः। इदानीं सुलोपविधिः प्रतिपाद्यते। तत्र सुलोपविधौ सूत्रद्वयं वर्तते। एतत्तदोः सुलोपो कोरण्यसमासे हलि इति सूत्रं प्रथमं। द्वितीयं सूत्रं सोचिलोपे चेत् पादपूर्णमिति सूत्रं। तत्र एतत्तदो सुलोपो कोरण्यसमासे हलि इति सूत्रं तावत् प्रथमं विचार्यते। एतत्शब्दस्य तत्शब्दस्य यः सु तस्य सोर् लोपो भवति। सूत्रस्य तावत् वृत्तिः वर्तते अककारयोरेतत्तदोर्यः सु तस्य लोपः स्याद् हलि न तु नयसमासे इति। उदाहरणे पश्यामः। एषस् विष्णु इत्यत्र एषस् इत्यत्र यः एतत्शब्दः वर्तते सः ककारघटितः नास्ति। तस्य ककाररहितस्य एतत्शब्दस्य यः सुः वर्तते एषस् इति सः, तस्मात् परतः विष्णुघटकः वकारो वर्तते स च हल्पदवाच्यः। तस्मिन् परतः एषस् इति सकारस्य लोपो भवति। नयसमासोऽपि अत्र न वर्तते। अतएव एषस् विष्णु इत्यत्र सकारस्य लोपे कृते एष विष्णुः इति विसर्गरहितं रूपं भवति। एवं सस् शम्भु इत्यत्र सस् इति सकारस्यापि तत्शब्दस्य परतः वर्तमानस्य लोपे कृते स शम्भु इति विसर्गरहितमेव रूपं सिद्धं भवति। एवं एतत्तदो सुलोपो कोरण्यसमासे हलि इति सूत्रेण एतत् शब्दात् परस्य तत्शब्दात् परस्य च सुशब्दस्य लोपः कृतः। सुलोपार्थं सूत्रम् एकं वर्तते।
सोचि लोपे चेत् पादपूरणमिति सूत्रं। सस् इति शब्दस्य सोर्लोपः स्याद् अचि पादश्चेत् लोपे सत्येव पूर्येत इति वृत्तिः। श्लोकनिर्माणादिषु तद्शब्दस्य सस् इति स्थितौ सकारस्य अन्त्यस्य लोपः अचि तदा भवति यदा लोपे कृते एव पादस्य पूर्तिः स्यात्। पादपूर्तौ तल्लोपमन्त्रा अन्य कश्चिद् उपायः न भवेत्। सैष दाशरथिरामः इत्युदाहरणे सस् एष इत्यस्यां स्थितौ सस् इति यः शब्दः तस्य सकारस्य यदि लोपः न क्रियते तदा स एष दाशरथी राम इति स्यात्। एवं च अष्टाक्षरम् अनुष्टुप् छन्दः न सिद्ध्येत्। अतएव तस्य सकारस्य लोपे कृते सैष इति अकारस्य एकारस्य च स्थाने वृद्धिरेचि इति सूत्रेण वृद्धौ कृतायां सैष इति रूपं सिद्धं भवति। एवं च सैष दाशरथी राम इति अष्टाक्षरम् अनुष्टुप् छन्दः सिद्धं भवति। पादश्चेत् लोपे सत्येव पूर्येत इति अवधारणं वृत्तौ वृत्तिकारेण दत्तम्। इदञ्च अवधारणं स्यश्छन्दसि बहुलम् इति पूर्वसूत्रात् बहुलग्रहणम् अनुवर्तते। तेन च यत्र लोपमन्तरापि पादपूर्तिः सम्भवति तत्र लोपः न भवति। यथा सोहमा जन्मशुद्धानाम् इत्यत्र यदि सत्शब्दस्य सकारस्य लोपः स्यात् तदा साहमा जन्मशुद्धानाम् इति दीर्घेण रूपं स्यात्, तथापि अष्टाक्षरं सिद्ध्यति, परन्तु तस्य सकारस्य लोपस्य आवश्यकता नास्ति। लोपाभावेपि सोहमा जन्मशुद्धानाम् इत्यत्र उत्वादिकृते अष्टाक्षरं छन्दः सिद्धं भवत्येव। अतएव तत्र साहमा जन्मशुद्धानाम् इति लोपः कालिदासेन न कृतः। एवं च अस्माभिः सुलोपविधायकमपि सूत्रद्वयं प्रतिपादितं संक्षेपेण। एवं अस्मिन् व्याख्यानांशे अस्माभिः विसर्गसन्धिः स्वादिसन्धिश्च संक्षेपेण प्रस्तुतः। तत्र तावत् विसर्गसन्धौ विधेयं दृष्ट्वा केचन विभागाः कृताः, स्वादिसन्धौ अपि विधेयमनुसृत्य केचन विभागाः कृताः। सिद्धान्तकौमुद्यां यथा क्रमः प्रतिपादितः सः क्रमश्च अस्माभिः कश्चित् इतस्ततः छात्राणां सारल्याय, छात्राणां सहजतया बोधाय कृतः। एवं पंचसन्धिप्रकरणे अस्माभिः विसर्गसन्धिः अपि सामान्यतः अधिगतः। नमस्कारः।